ஸ்ரீமத் பாகவத மகாபுராணம் மூன்றாவது ஸ்கந்தம் அத்தியாயம் 6. ஸ்ரீமத் பாகவத மகாபுராணம் தேர்டு ஸ்கந்தா சாப்டர் 6. விராட் சரீரத்தின் உற்பத்தி. ரிஷிருவாச்ச இதி தாசாம் ஸ்வசக்தீனாம் சதீனாமசமேத்ய சஹ பிரசுப்தலோகதந்த்ராணாம் நிஷாம்ய கதிமீஸ்வரः காலசம்யாம் ததா தேவீம் பிப்ரச்சக்திம் முருக்ரமः त्रयोविंशति தத்வானாம் கணம் யுகபதாவிशत् सोऽनुप्रविष्टो भगवान् चेष्टारूपेण तं गणं भिन्नं संयोजयामास सुप्तं कर्म प्रबोधयन् प्रबुद्धकर्मा दैवेन त्रयोविंशतिको गणः प्रेरितो जनयस्त्वाभिर्मात्राभिरतिपूरुषं परेण विशता स्वस्मिन् मात्रया विश्वसृग्गणः सुक्षोपान्योन्यमासाद्य यस्मिन् लोकाश्चराचराः हिरण्मयः स पुरुषः सहस्रपरिवत्सरान् आण्डकोश उवासाप्सु सर्वसत्त्वोपबृंहितः स वै विश्वसृजां गर्भो देवकर्मात्मशक्तिमान् विबभाजात्मनात्मानम् एकधा दशधा त्रिधा एष ह्येषेष सत्त्वानाम् आत्मां स परमात्मनः आद्योऽवतारो यत्रासौ भूतग्रामो विभाव्यते साध्यात्मसादिदैवश्च साधिभूत इति त्रिधा विराट् प्राणो दशविध एकदा हृदयेन च स्मरन् विश्वसृजामीशो विज्ञापितमदोक्षजः विराजमतपत्स्वेन तेजसैषां विवृत्तये अथ तस्याभितप्तस्य कति सायत्तनानिह निरभित्यन्त देवानां तानि मे गततः शृणु तस्याग्निरास्यं निर्भिन्नं लोकपालो विशत्पदं वाचा स्वांशेन वक्तव्यं ययासौ प्रतिपद्यते निर्भिन्नं तालुवरुणो लोकपालो विशुद्धरेः जिह्वयांशेन चरसं ययासौ प्रतिपद्यते निर्भिन्ने अश्विनौ नासे विष्णोराविशतां पदं घ्राणेनांशेन गन्धस्य प्रतिपत्तिर्यतो भवेत् निर्भिन्ने अक्षिणी त्वष्टा लोकपालो विशद्विभोः चक्षुषांशेन रूपाणां प्रतिपत्तिर्यतो भवेत् निर्भिन्नान्यस्य चर्माणि लोकपालो निलोविशत् प्राणेनांशेन संस्पर्शं येनासौ प्रतिपद्यते कर्णावस्य विनिर्भिन्नौ धिष्ण्यं स्वं विविशुर्दिशः श्रोत्रेणांशेन शब्दस्य सिद्धिं येन प्रपद्यते त्वचमस्य विनिर्भिन्नां विविशुधिष्ण्यमोक्षधीः अंशेन रोमभिकण्डूं यैरसौ प्रतिपद्यते मेढ्रं तस्य विनिर्भिन्नं स्वधिष्ण्यं क उपाविशत् रेतसांशेन येनासा वानन्दं प्रतिपद्यते खुदं पुंसो विनिर्भिन्नं मित्रो लोकेश आविशत् पायुनांशेन येनासौ विसर्गं प्रतिपद्यते हस्तावस्य विनिर्भिन्ना विन्द्रस्वर्पतिराविशत् वार्तयांशेन पुरुषो यया वृत्ते। मुक्तिं प्रपद्यते। पादावस्य विनिर्भिन्नौ लोकेशो विष्णुराविशत्। गत्या स्वांशेन पुरुषो यया प्राप्यं प्रपद्यते। बुद्धिं चास्य विनिर्भिन्नां वागीशो धिष्ण्यमाविशत्। बोधेनांशेन बोद्धव्यं प्रतिपत्तिर्यतो भवेत्। हृदयं चास्य निर्भिन्नं चन्द्रमा धिष्ण्यमाविशत्। मनसांशेन येनासौ विक्रियां प्रतिपद्यते। आत्मानं चास्य निर्भिन्नम् अभिमानो विशत्पदम्। कर्मणांशेन येनासौ कर्तव्यं प्रतिपद्यते। सत्त्वं चास्य विनिर्भिन्नं महान् धिष्ण्यम् उपाविशत्। चित्तेनांशेन येनासौ विज्ञानं प्रतिपद्यते। शीर्ष्णोऽस्य द्यौर्धरापद्भ्यां कं नाभेरुदपद्यत। गुणानां वृत्तयो येषु प्रतीयन्ते सुरादयः। आत्यन्तिकेन सत्त्वेन दिवं देवा प्रपेधिरे। धरां रजस्वभावेन पणयो ये च ताननु। तार्तीयेन स्वभावेन भगवन्नाभिमाश्रिताः। उभयोरन्तरं व्योम ये रुद्रपार्षदां गणाः। मुखतो वर्तत ब्रह्म पुरुषस्य गुरुत्वः। यस्तून्मुखद्वाद्वर्णानां मुख्यो भूद्ब्राह्मणो गुरुः। बाहुभ्यो वर्तत क्षत्रं क्षत्रियस्ततनुव्रतः। यो जातस्त्रायते वर्णान् पौरुषकण्टकक्षतात्। विशो वर्तन्त तस्योर्वोर्लोकवृत्तिकरीर्विभोः। वैश्यस्तदुद्भवो वार्तां नृणां य समवर्तयत्। पद्भ्यां भगवतो जज्ञे शुश्रूषा धर्मसिद्धये। तस्यां जातः पुरा शूद्रो यद्वृत्त्या तुष्यते हरिः। एते वर्णा स्वधर्मेण यजन्ति स्वगुरुं हरिं। श्रद्धयात्मविशुद्ध्यर्थं यज्जाता सह वृत्तिभिः। एतत्क्षत्तर्भगवतो दैवकर्मात्मरूपिणः। कश्रद्धयादुपाकर्तुं योगमायाबलोदयम्। अथापि कीर्तयाम्यङ्ग यथा मति यथा श्रुतं। कीर्तिं हरे स्वां सत्कर्तुं गिरमन्याभिदासति। एकान्तलाभं वचसो नुपुंसां सुश्लोकमौलेर्गुणवादमाहुः। श्रुतेश्च विद्वद्भिरुपाकृतायां कथासुधायामुपसम्प्रयोगम्। आत्मनो वसितो वत्स महिमा कविनादिना। संवत्सरसहस्रान्ते धिया योग विपक्वया। अथो भगवतो माया मायिनामपि मोहिनी। यत्स्वयं चात्मवर्त्मात्मा न वेद किमुतापरे। यतो प्राप्य न्यवर्तन्त वाचश्च मनसा सह। अहं चान्य इमे देवास्तस्मै भगवते नमः. ஸ்ரீமத்பாகவத மகாபுராணம் மூன்றாவது ஸ்கந்தத்தில் ஆறாவது அத்தியாயம் சம்பூர்ணம். கோபிகா ஜீவனஸ்மரணம் கோவிந்தா கோவிந்தா நாராயணா அகில குரு பகவன் நமஸ்தே.